भावयामि शम्भुसूनुनायकं गजाननं पूर्ववस्त्रपूजितामिदूमपादमङ्गलं भिन्ननन्दशुभ्ररूपधारणाद्यपालिनं कर्णताललोहमादभुञ्जसर्वशृङ्गिनं भावयामि शक्तिपुत्रनायकं गजाननं अंकुशादिधारयन्दूयमानपाणिनं सिद्धिबुद्धिपार्श्वयुक्तलक्षणाङ्गरूपकं रावणादिसेव्यमानपादपङ्कजाङ्गिनं भावयामि षण्मुखाग्रसोदरं गजाननं कार्यपूर्वकार्यसिद्धिकारणाग्रदीवनं विश्वरूप विश्वनेत्र विश्ववन्द्यसुन्दरं लड्डुकादि मुख्यभक्षयितृसालसङ्गितं भावयामि शैलदेशभासिनं गजाननं एकदन्तमुण्डिराजध्यक्षराजदन्दिनं पन्नकाङ्गपार्श्वयुक्तचारुवक्त्रहस्तिकं शङ्खघोषमन्दगामदीप्यमग्धपूर्वजं भावयामि भक्तकोटिवन्दितं गजाननं भावयामि भक्तकोटिवन्दितं गजाननम्। ॐ मकारं पशुरूपं स्यात् गदारं प्रतिरूपकं मकारं पाशरूपं स्यात् त्रिपदार्थस्य लक्षणम् आगमं चेति विख्यातं फलविद्यामयं भवेत् वृषाधिरूढं देवेशं सर्वलोकैककारणं ध्यायेत् ब्रह्मादिभिः